गौरी उवाच येषोऽति चपलो दैत्यान् बाल्येऽपि नाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिसत्तमा दैत्यानानाविधा दुष्टाः साधुदेवद्रुहखला अतोऽस्य कण्ठे किंचित्त्वं रक्षार्थं बद्धुमर्हसि। मुनिर्उवाच ध्यायेत् सिंहगतं विनायकममुं दिग्बाहुमाध्ये युगे त्रेतायान्तु मयूरवाहनममुं षड्बाहुकं सिद्धिदम् द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्धदं सर्वदा। विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रूयुगं तु महोदरः नयने फालचन्द्रस्तु गजास्यस्त्वोष्ठपल्लवौ जिह्वां पातु गणक्रीडाचिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्धदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्दौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महन् धराधरः पातु पार्श्वौ पृष्ठं विघ्नविनाशनः